यत्तद्वद्घटिता विभान्ति नगरेष्वट्टालिका मालिका वस्तुं तत्र न ते दिनानि कतिचित् कोणोऽपि वास्तूयते कृष्टैरन्न च यैस्तवैव भरिता कोष्ठाय दीया भृशम् तस्यान्न प्रसृतिर्मनाक् प्रसरति क्षुद्रार्भकेभ्यो न ते उत्थानाय समर्पितस्तव निजो देहोऽपि येषां पुरे सम्प्रत्युद्धरणाय ते किल करस्तेषाम किञ्चित् करः कर्तुं स्वर्गसुचारु जीवितगतिं येषां त्वया रौरवास् सोढः सम्प्रति घस्मरां विषहसे तेषां जगुप्सादृशम् आपन्नस्य पुरे पुरस्तव करात् ग्रामोऽपि विभ्रश्यते हित्वा दैव दरिद्रनैजमुडुपं सच्छिद्रनौ सेविता आयातं सुखजीवनं मृगयितुं यस्यां नगर्यां त्वया दुर्दैवादिहतेन वापि सुलभो मृत्युः प्रतिष्ठायुतः नो बन्धुस्तरलान्तरोऽत्र सरलः स्वामी खरो निष्ठुरः पाल्यो न त्वमिहासि वा करुणया शोष्योऽसि दासेरकः जानीहि क्षणतृष्णिकाः तमते दूरापकृष्टैषते नो ग्रामः परदुःखदुःखित इदं पाषाणपूर्णं पुरम् नो ग्रामश्चिरहापितस्तव वशे दूरं सुदूरे स्थितः ग्रावीभूतमथो हितं न नगरं तुभ्यं चिराराधितम् नीचर्णेत्रिभिरञ्चितो हतबलो देशो न दिष्टायते विश्वे विश्वगपीह हन्त शरणं शीर्णस्पृहाणां नवः